अथ कृष्णाष्टकम्। ॐ अस्मद्गुरुभ्यो नमः। वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। अतसी पुष्पसङ्काशम् हारनूपुरशोभितम् रत्नकङ्कणकेयूरम् कृष्णं वन्दे जगद्गुरुम्। कुटिलालकसंयुक्तम् पूर्णचन्द्रनिभाननम् विलसत्कुण्डलधरम् कृष्णं वन्दे जगद्गुरुम्। मन्दारगन्धसंयुक्तम् चारुहासं चतुर्भुजम् बर्हिपिञ्छावचूडाङ्गम् कृष्णं वन्दे जगद्गुरुम्। उत्फुल्लपद्मपत्राक्षम् नीलजीमूतसन्निभम् यादवानां शिरोरत्नम् कृष्णं वन्दे जगद्गुरुम्। रुक्मिणीकेलिसंयुक्तम् पीताम्बरसुशोभितम् अवाप्ततुलसीगन्धम् कृष्णं वन्दे जगद्गुरुम्। गोपिकानां कुचद्वन्द्व कुङ्कुमाङ्कितवक्षसम् श्रीनिकेतं महेश्वासम् कृष्णं वन्दे जगद्गुरुम्। श्रीवत्साङ्कं महोरस्कं वनमालाविराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुम्। कृष्णाष्टकमिदं पुण्यं प्रातरुत्थाय यः पठेत् कोटिजन्मकृतं पापं स्मरणेन विनश्यति। ॐ अस्मद्गुरुभ्यो नमः।